व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रविषये विचारः भवति। एतस्मिन् सूत्रे अत्र पूर्वसूत्रात् अत्र उदात्त इत्यस्य अनुवृत्तिर्भवति। किंच तत्सूत्रं यस्मात् अत्र अनुवृत्तिर्भवति उदात्तपदस्य तद्विषये वयं विचारयामः। तत्सूत्रमस्ति कर्षात्वतो घयोन्त उदात्तः। कर्षात्वतो घयोन्त उदात्तः इति सूत्रात् उदात्त इति पदस्य अनुवृत्ति एतस्मिन् सूत्रे भवति। तदा एतस्य सूत्रस्य अर्थः सम्पद्यते यस्मिन् अनुदात्ते परतः उदात्तः लुप्यते तस्य अनुदात्तस्य आदिः उदात्तः भवति। अर्थात यस्मिन् अनुदात्ते परे केनापि सूत्रविशेषेण उदात्तस्य लोपः भवति तत्र लुप्तोदात्तात् वर्णात् परस्य अनुदात्तस्य आदिः उदात्तः भवति। अत्र प्रयोगः अत्र दत्तः वर्तते। कुमारी कुमार ई कुमारी। कुमार शब्दः पिशोन्तोदात्तः इति सूत्रेण अन्तोदात्तः भवति। ई इत्यत्र ङीप् इति वर्तते। स्वरूपम् एवं वर्तते। अत्र कुमारत्व वयो विशिष्टा स्त्री कुमारी। अत्र कुमारत्व वयो विशिष्टा स्त्री कुमारी इति विग्रहः। अत्र कुमार शब्दः तस्मात् वयसि प्रथमे इति सूत्रेण अत्र ङीप् प्रत्ययः वर्तते। तत्र किमस्ति? कुमार शब्दः यथा पूर्वमस्माभिः उक्तं फिषोन्तोदात्तः इति सूत्रेण अन्तोदात्तः भवति। ङीप् इति प्रत्ययः यः वर्तते सः अनुदात्तौ सुप्पितौ इति सूत्रेण अत्र अनुदात्तः वर्तते। अत्र ङीप् परे भासंज्ञायां जातायां यस्येति च इति सूत्रेण कुमार घटक कारस्य लोपः भवति। तत्र उदात्तस्य लोपः अनुदात्ते परे भवति। यत्सेत् इति सूत्रेण लोपः जायते तथा पूर्वमस्माभिः उक्तम्। अत्र किं भवति? अत्र यः अनुदात्तः कुमारी घटकः ईकारः सः अनेन सूत्रेण
उदात्तः भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। अत्र एवं विचारणीयमस्ति यत् अत्र यथा पूर्वम् अस्माभिः उक्तम् आसीत्, अत्र ङीपि अनुदात्ते परे उदात्तः लोप्यते, अनुदात्तः ङीप् उदात्तः भवति। अत्र भस्य टेर् लोपः एतस्य अन्यत् उदाहरणं वर्तते, यथा पथः इत्यस्य। अत्र पथिन् इति शब्दः, पथिन् शब्दात् शस् विभक्तिः पथिन् शस् इति भवति। पथिन् इति शब्दः अन्तोदात्तः वर्तते, कृषोन्तोदात्तः इति सूत्रेण। शस् प्रत्ययः अनुदात्तौ सुपितौ इति सूत्रेण अनुदात्तः वर्तते। अत्र भवसंज्ञायां जातायां टेः इति सूत्रेण पथिन् घटकस्य टेः इन् इति भागस्य लोपः भवति। शस् घटकः शस् इत्यत्र यः अस् इति अवशिष्यते सः अनुदात्तः, यथा पूर्वम् अस्माभिः उक्तम् अनुदात्तु सुपितौ इति सूत्रेण। पथिन् अत्र इन् इति इ यः वर्तते सः उदात्तः वर्तते। तो तस्मिन् शस् प्रत्यये अनुदात्ते परे अत्र उदात्तस्य टेः इन् घटकस्य ईकारस्य लोपे सति अत्र शस् प्रत्यय घटकः आदि अकारः सः उदात्तः भवति इति एतस्य स्वरूपम्। एवमेव पथः इत्यत्र पथा इत्यत्र पथे इत्यत्र अर्थात् शशादि विभक्तिषु सर्वत्र शशादिषु अजादिषु विभक्तिषु यत्र भवसंज्ञा भवति टेर्लोपस्य भवति तत्र सर्वत्र यः सुप् प्रत्ययः पूर्वम् अनुदात्तः भवति टेर्लोपे सति सः उदात्तः जायते इति तात्पर्यं वर्तते। एवमेव अपरमपि उदाहरणं वर्तते, कुमुद नड वेतसेभ्यो डमतु इति सूत्रं वर्तते। या कुमुद शब्दात् नड शब्दात् वेत शब्दात् च डमतु प्रत्ययं विदधाति। अत्र कुमुदवत् कुमुद मत इति स्वरूपं वर्तते। कुमुदवत् इत्यत्र कुमुद इति शब्दः वर्तते, नड इति शब्दः वर्तते, वेतस् इति शब्दः वर्तते, वेतस इति अर्थात् अकारान्तः एते सर्वे वर्तन्ते। डमतु प्रत्ययत्र टेर् लोपः भवति भसंज्ञायाः सत्त्वात्। तेन कुमुद घटकस्य कुमुद इत्यत्र दकार घटकः अकारः, नड इत्यत्र डकार घटकः अकारः, वेतस अत्र सा घटकः अकारः, एतेषां लोपः भवति। कुमुदमत् नड्मत् एवं वेतस्मत् इत्यवस्था अत्र वर्तते। अत्र न कुमुद नड वेतस एते सर्वेपि शब्दाः भिषोन्तोदात्त सूत्रेण अन्तोदात्ताः वर्तन्ते। मत् डमतु इत्यत्र अवशिष्टः भवति मत् इति भागः। तत्र म घटकः यः अकारः सः अनुदात्तौ सुप्पितौ इति सूत्रेण अत्र अनुदात्तः भवति। तस्मिन् अनुदात्ते परे कुमुद इत्यत्र दा घटकस्य उदात्तस्य अकारस्य, नड इत्यत्र डा घटकस्य उदात्तस्य अकारस्य, वेतस इत्यत्र सा घटकस्य उदात्तस्य अकारस्य लोपः भवति। फलतः अत्र डमतु प्रत्ययस्य यः मकार घटकः अकारः सः उदात्तः भवति अनेन सूत्रेण। अनन्तरं मकारस्य स्थाने मातुब्धायस्य मतोर्वयोः दिभ्यः इति सूत्रेण मकारे कृते स्वादिकार्ये च सति कुमुद्वान् नड्वान् वेतस्वान् इति स्वरूपं भवति। अत्र काशिकाकारः कथितवान् यत् अस्माभिः पूर्वं उदीरितं, कुमुदादयोः अन्तोदात्ताः डमतु अनुदात्तः। कथम् अनुदात्तः, कथम् एते उदात्ताः? पिषोन्तोदात्तः इति सूत्रेण एते उदात्ताः वर्तन्ते, उदात्तान्ताः। अथ च डमतु प्रत्ययस्य मकार घटकः आकारः अनुदात्तः भवति, अनुदात्तः सुप्पितौ इति सूत्रेण। अनुदात्तस्य च इति किम्?
यत्र उदात्ते परे अनुदात्तस्य लोपः भवति इति यत्र अनुदात्ते परे उदात्तस्य लोपः भवति तस्य अनुदात्तस्य स्थाने उदात्तः भवति इति कथने तत्र अनुदात्तस्य स्थाने उदात्तः इति कथनस्य का आवश्यकता वर्तते? तदा उच्यते प्रासंगम वहति प्रासंज्ञः एवं अत्र स्वरूपं वर्तते। प्रासंगम वहति इति विग्रहे अत्र तद्भातिरथयुः प्रासंगे इति सूत्राधिकारे यत् प्रत्ययस्य प्रागितात् यत् इत्यत्र यत् प्रत्ययः अत्र अनुवर्तते, तेन प्रासंगम वहति प्रासंज्ञः इत्यत्र प्रासंग शब्दात् यत् प्रत्ययः यत् अत्र तित् स्वरितम् इत्यनेन स्वरितं भवति। यकार घटकः यकारः या स्वरितः तस्मिन् स्वरिते यकारे यकार घटके तत्र अकारे सति तस्मिन् परे अत्र भसंज्ञायां जातायां प्रसंग घटकस्य उदात्तस्य ग घटकस्य अकारस्य लोपः भवति। अत्र लोपः भवति किन्तु अनुदात्ते तत्र अनुदात्ते परे न भवति उदात्तस्य लोपः, अपि स्वरिते परे भवति। अत्रापि स्यात् स्वरितस्य स्थाने उदात्तता स्यात् तन्न भवेत् इति कृत्वा अत्र अनुदात्तस्य इति कथनं वर्तते। तदा उच्यते नै तदस्ति प्रयोजनं स्वरिते हि विधीयमाने परिशिष्टम् अनुदात्तम्। यदा स्वरित विधानं भवति तर्हि परिशिष्टम् अनुदात्तं भवति। तत्कुतः उदात्तलोपः? उदात्तलोपः एव न स्यात्। तदा उच्यते तदेतत् अनुदात्त ग्रहणम् आदेः अनुदात्तस्य उदात्तार्थम्। अत्र अनुदात्त ग्रहणं यद् वर्तते तत् एतदर्थं यत् आदेः अनुदात्तस्य उदात्तार्थम् आदेः उदात्तस्य अनुदात्तः भवति। अन्तः इति प्रकृतत्वात् अन्तस्य मा भूत्। यथा अत्र मा धुक्षाताम् मा हि धुक्षाताम् अत्र अन्ते न भवेत्। अत्र किमस्ति? अत्र दुः धातोः लुङ्लकारे आत्नेपदे आताम् इत्यत्र आताम् आथाम् उभयत्र अत्र चिली प्रत्ययः चिलेः स्थाने अक्सा भवति। अदुपदेशात् इत्यत्र ल सार्वधातुकम् अनुदात्तं भवति। ल सार्वधातुकम् अत्र भवति आताम् आथाम् इति तत् अनुदात्तं भवति। स प्रत्ययः प्रत्ययस्वरेण उदात्तः वर्तते। अत्र सस्याचि इति सूत्रेण सा घटकस्य अकारस्य लोपः भवति। अत्र तेन किम् आयाति? अत्र माङ्गः प्रयोगः अडागम निवृत्त्यर्थः वर्तते। अटि इति सति पदम् आद्युदात्तं भवति। यतोहि लुङ् लङ् लृङ् षडुदात्तः इत्यनेन अट् उदात्तः भवति। तत्र ही शब्द प्रयोगः ही च इति निघात प्रतिषेधार्थः। तत्र असति अनुदात्त ग्रहणे आताम् आथाम् इत्यत्र द्वितीयस्य अचः उदात्तः स्यात् अन्ताधिकारस्य सत्त्वात्। यदा अनुदात्त ग्रहणम् अस्माभिः क्रियते तदा अत्र आदेः भवति अन्तस्य न भवति। इदं तु यत्रोदात्त लोपः इत्युच्यमाने कथम अन्त्यस्य प्रसंगः इति कश्चन ब्रूते चेत् तत्र एवं कथनीयं न हि तदुदात्त लोपस्य निमित्तम्। अत्र यत्रोदात्त लोपः इत्युच्यमाने कथम अन्त्यस्य प्रसंगः स्यात् उच्यते न हि तत् उदात्त लोपस्य निमित्तं वर्तते। उच्यते आदेरपि तर्हि प्राप्नोति तस्य अनुदात्तस्य लोपं प्रत्ययनिमित्तत्वात् अक्सस्याचि इत्यत्र अजादौ प्रत्यये परे एव तत्र लोपः भवति। अतः यत्र प्रत्यये परे उदात्त लोपः तत्संबंधिनः अनुदात्तस्य उदात्तः भवति इति सूत्रार्थः अस्माभिः अंगीक्रियते। एवं रूपेण अत्र विचारः वर्तते।
यत्रोदात् इति यत्र किमर्थम् अत्र वर्तते इत्यविषये अत्र काशिकाकारः भवति भार्गवः भार्गवौ भृगवः अत्र एवं वर्तते। अत्र भृगुशब्दात् भृगोरपत्यं पुमान् इति विग्रहे अत्र अणप्रत्ययः भवति। अणप्रत्यये सति अण् इति उदात्तः भृगु इति अन्तोदात्तः भृगु अ इत्यवस्थायाम् अत्र आदिवृद्धौ सत्यां भार्गु अ इत्यत्र गुणे अवादेशे भार्गवः भार्गवौ इति भवति। बहुत्वविवक्षायां तत्र अपत्य प्रत्ययस्य लोपः भवति, तेन भृगवः इत्येव भवति। प्राक् सुबुत्पत्तेः गोत्रप्रत्ययस्य लुक् जायते। अतः अतएव अत्र यत्र इति कथनं वर्तते, तेन अत्र दोषः न भवति। एवं उदात्तग्रहणं किं वैदी औरुवि इत्यत्रापि कार्यस्य सिद्ध्यर्थम्। अत्र विद शब्दात् विदादिभ्यः यय इति ययन्तात् वैद्य शब्दात् आसानग्रवाद् ययो ङिन् इति ङिन् भवति। अत्र ययन्तात् अत्र इत्यादि तत् नित्यम् इत्यनेन अद्युदात्तः भवति वैद्य शब्दः और्व शब्दः, अतः अन्तः अनुदात्तः भवति, अतएव उदात्तग्रहणम् अत्र कृतं वर्तते। तो एवं भूयान् विचारः काशिका ग्रन्थेऽपि एतस्मिन् सूत्रे वर्तते। अधुना वयम् अत्र भाष्यदृष्ट्या एतत् सूत्रविषये विचारयामः। भाष्यकारः अत्र किं वक्ति, कीदृशं व्याख्यानं भाष्यकारस्य वर्तते। भाष्यकारः अत्र वस्तुतः तथैव पृच्छति अनुदात्तस्य इति किमर्थम् इत्येव प्रश्नः वर्तते। यत् अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रे अनुदात्तस्य ग्रहणं किमर्थं वर्तते इति प्रश्नः जायते। भाष्यकारः कथयति प्रासंगं वहत् इति प्रासंग्यः। अत्र किं भवति, अत्र यत् प्रत्ययः यथा पूर्वमस्माभिः उक्तं स्वरितः भवति स्वरितम् इत्यनेन, अतः अत्र दोषः न स्यात्। एतदर्थम् अत्र अनुदात्तग्रहणं कर्तव्यम्। यत्रोदात्तलोपः इत्येव अनुदात्ते लोपे लभ्यते, न हि अन्यत्र उदात्तः लुप्यते, अत्रैव स्यात्। एतदर्थम् अत्र अयं प्रश्नः। अत्र वस्तुतः प्रसङ्गशब्दः वर्तते। प्रसङ्गशब्दात् अत्र कर्मणिकः प्रसज्जते यः सः प्रासङ्गः, कर्मणिकः प्रत्ययः अत्र वर्तते। थाथादिस्वरेण अत्र अन्तोदात्तः भवति। तद्भातिरिति युग प्रासंगे यथा पूर्वमस्माभिः उक्तम्, अत्र यत् प्रत्ययः स्वरितं यदि स्वरितः स भवति, स्वरिते परे अत्र कारस्य लोपः। फलतः अत्र तत्र उदात्तः न भवेत् इति कृत्वा अनुदात्तस्य इति कथनं वर्तते। उदात्तलोपे स्वरितोदात्तयोः अभावात् अनुदात्तग्रहणानर्थक्यम् इति प्रश्नः इति समाधानं तत्र आक्षेपः वर्तते। क्षम्यताम्। अनुदात्तस्य इति पदस्य प्रत्याख्यानं कर्तुम् अत्र वार्तिककारः एतद् वार्तिकम् उपन्यस्तवान्। उदात्तलोपे स्वरितोदात्तयोः अभावात् अत्र कथ्यते। यत्र उदात्तस्य लोपः भवति तत्र अनुदात्ते परे एव लोपः, तत्र न उदात्तः स्वरितः वा न भवति इति कथनस्य आशयः। न हि कश्चित् उदात्तः उदात्ते स्वरिते वा लुप्यते, सर्वः अनुदात्ते एव। एवं भूतः कश्चन उदात्तः नास्ति यः उदात्ते स्वरिते वा लुप्यते, सर्वः अनुदात्ते एव लुप्यते। तर्हि भवान् इत्थं कथं कथयति? अधुनैव उदाहरणम् अस्माभिः दत्तं यत् प्रासंगं वहत् इति प्रासंज्ञः। अत्र यत् प्रत्ययः, यत् प्रत्यय घटकः यः यकार घटकः अकारः, सः स्वरिते सूत्रेण स्वरितः भवति। तस्मिन् स्वरिते परे प्रासंग अत्र ग घटकः अकारः यः उदात्तः, तस्य लोपः भवति यस्येति च इति सूत्रेण। तर्हि कथं भवान् कथयति लोपः न भवति? अत्र तु भवति, स्वरिते परे भवति।
का एषोऽपि निघाते कृते अनुदात्ते एव लुप्यते। किं तात्पर्यम्? अर्थात अत्र प्रासंग्य इति भवति। प्रासंग्य इत्यत्र यह यत् प्रत्ययः अत्र जायते। अत्र प्रासंग या इत्यवस्थायाम् अत्र निघातः भवति। यकार घटकः अकारः अत्र अनुदात्तः भवति। कथं भवति अनुदात्तः? अनुदात्तं पदमेकवर्ज्यम् इति सूत्रेण भवति, निघातः भवति। अत्र अनन्तरं तस्मिन् अनुदात्ते परे अत्र ग घटकस्य अकारस्य उदात्तस्य लोपः भवति। अनन्तरं यत् प्रत्ययः स्वरितः उदात्तः भवति एवं रूपेण अत्र समाधानं करणीयं भवति। उच्यते एषोऽपि निघाते कृते अनुदात्ते यथा कथितवान् भवान्, तत्र इदम् इह सम्प्रदार्यं निघातः क्रियतां लोप इति किम् अत्र कर्तव्यम्? अर्थात् लोपस्यापि प्राप्तिर्भवति, अनुदात्तं पदमेकवरजम् इत्यत्र अनुदात्तस्यापि प्राप्तिर्भवति। पूर्वं किं स्यात्? लोपः स्यात् अथवा अत्र अनुदात्तः स्यात्। किं भवेत् इति निश्चेतव्यम् अस्माभिः। भाष्यकारः कथयति परत्वाल्लोपः, लोपः परः वर्तते, अतः पूर्वं लोपः अनन्तरं स्वरप्रसंगः। तदा उच्यते एवं तर्हि अयमद्य निघातस्वरः सर्वस्वराणाम् अपवादः। यः अत्र निघातस्वर अनुदात्तं पदमेकवर्जं यः वर्तते सः सर्वस्वराणाम् अपवादः, सर्वेषां स्वराणाम् अपवादः भवति। न च अपवाद विषयः उत्सर्गः अविनिविशते, न च अपवाद विषये उत्सर्गः निविशते। अतः अपवाद विषये उत्सर्ग शास्त्रस्य प्रवृत्तिर्न भवति इत्यर्थः। कथमिति परिभाषा वर्तते। पूर्वं हि अपवादाः अविनिविशन्ते, पश्चात् उत्सर्गः। पूर्वम् अपवाद शास्त्राणां प्रवेशः भवति, अनन्तरम् उत्सर्ग शास्त्राणां प्रवेशः भवति। अपि च प्रकल्प चापवाद विषयं तत उत्सर्गः अविनिविशते। अपवाद विषयं प्रकल्प, प्रकल्प अर्थात तेषां परिकल्पनं विधाय तान् अतिरिच्य अन्यत्र अपवाद उत्सर्ग शास्त्राणां प्रवृत्तिर्भवति। तन्न तावदत्र कदाचित् अन्तोदात्तः थाथादिस्वरः भवति। तन्न तावत् कदाचित् अन्तोदात्तः थाथादिस्वरः भवति। कथं न भवति? अर्थात एवं भवान् यद् वदति यत् तावत् उत्सर्ग शास्त्राणि प्रवर्तन्ते यावत् अपवाद शास्त्रे प्रवृत्तिर्न भवति इति भवता कथनं? तर्हि यावत् तत्र तावत् कदाचित् अन्तोदात्तः थाथादिस्वरः न भवति, या अपवादं निघातं प्रतीक्षते। उच्यते तत्र निघातः क्रियतां लोप इति। किमत्र करणीयं? निघातः करणीयः, लोपः करणीयः। यद्यपि परत्वात् लोपः सः असौ अविद्यमानोदात्तः अनुदात्ते लुप्यते। अविद्यमानः उदात्तः उदात्ते लुप्यते। अर्थात अलब्धोदात्त गुणः एव आकारः लुप्यते इत्यर्थः। तस्य उदात्तत्वं नैव जातम्, उदात्तात् प्रागेव लुप्यते आकारः। तदेवम् अनुदात्त ग्रहणं प्रत्याख्यातम् एवं रूपेण अनुदात्त ग्रहणस्य प्रत्याख्यानं जायते इति एवं रूपेण अत्र विचारः कृतः वर्तते। इति वार्तिकरीत्या एतस्य प्रत्याख्यानं भवति इति उच्यते। अत्र नागेशः किञ्चित् विचारयति। नागेश दृष्ट्या वयं
विचारं कुर्मः। नागेशः किं कथयति, कस्मिन् विषये कथयति। अत्र नागेशः कथयति तत्र यह भाष्यग्रन्थः अत्र वर्तते परत्वाल्लोपः अत्र कथितं वर्तते, तद्विषये अत्र उच्यते। स्वरितात् परत्वात् लोपे प्रत्ययस्य अविद्यमानोदात्तत्वादेव अनुदात्ते परे लोपसत्वात् अनुदात्तग्रहणेऽपि दोषात् मदुक्तरीत्यैव उदात्तलोपे एव नास्तीति त्वयापि वाच्यम्। एवं अनुदात्तग्रहणं व्यर्थमेव इति भावः अविद्यमानोदात्तः अनुदात्ते लुप्यते इति तत्र पाठः स्वीक्रियते। एतेन अनुदात्तस्य इति पदसत्त्वेऽपि तस्य अविद्यमानोदात्तस्य इत्येव अर्थः इति सूचितम्। अविद्यमानोदात्त इत्युदात्त शब्दः गुणमात्रपरः अतएव अलब्धेति इत्युक्तं वर्तते। एवं नागेशः अपि अत्र व्याख्याति। अत्र वार्तिककारः एतद्विषये किञ्चित् वदति। अत्र यद्यपि भाष्यकारः एवं रूपेण अनुदात्तस्य एतस्य प्रत्याख्यानं करोति, तर्हि अनुदात्तस्य प्रत्याख्यानं भवितुमर्हति वा इति प्रश्नः जायते। वस्तुतः किमस्ति, अत्र का दृष्टिः वर्तते पाणिनेः, येन पाणिनिः एतस्मिन् सूत्रे अनुदात्तस्य यत्रोदात्तलोपः इति करोति। तन्मते यस्य यत्र यस्य स्वरस्य प्राप्तिः सः स्वरः तत्र प्रवर्तते। प्रासंग इति शब्दः अन्तोदात्तः थाथादिस्वरेण वर्तते। तस्मात् विहितः यः यत् प्रत्ययः सः तिस्वरितमित्यनेन स्वरितः भवति, स्वयमेव स्वरितः जायते। अतः अनुदात्तपरता भवत्येव नहीं। फलतः अत्र अनुदात्तग्रहणं न स्यात्, तर्हि स्वरिते परे यः उदात्तस्य लोपः भवति तत्रापि स्वरितस्य तत्र उदात्तप्रसङ्गः स्यात्। एतदर्थम् अत्र अनुदात्तग्रहणं कृतं वर्तते। अत्र यः अत्र कथयति भाष्यकारः, यः वार्तिककारो वा, एषोऽपि निघाते कृते अनुदात्ते एव लुप्यते। अत्र अनुदात्तं पदमेकवर्जम् इत्यस्य प्रसङ्गः कथं स्यात्। अत्र थाथादिस्वरेण कृत्स्वरः उदात्तः भवति, अनन्तरम् अत्र तद्धित प्रत्ययः प्राप्नोति। सतिशिष्टस्वरः अत्र प्रत्ययस्वरः भवति, यत् प्रत्ययस्वरः तेन स्वरितः एव भवति तत्र। अनन्तरं यदा अत्र तत्र अकारस्य लोपः भवति उदात्तस्य तस्मिन् परे, तत्र सः स्वरितः एव तिष्ठेत्। अनुदात्तं पदमेकवर्जम् इति सूत्रेण प्राघटकः यः अकारः, सघटकः यः अकारः, स एव अत्र अनुदात्तः स्यात्। यः घटकः अकारः स्वरितः एव स्यात्। अतः न कश्चन दोषः इति वक्तुं शक्यते पाणिनिदृष्ट्या। भाष्यकारोऽपि तथैव स्वीकरोति, किन्तु वार्तिकदृष्ट्या तथा एवं स्वीकृतवान् यत् यतो हि अत्र अनुदात्तस्वरः सर्वेषाम् अपवादः, तो यावत् अपवादशास्त्रं न प्रवर्तेत तावत् अन्यस्य उत्सर्गशास्त्रस्य प्रवृत्तिः न भवितुमर्हति इति रीत्या तथा उक्तवान्। यदि तथा एवं रीत्या तु वक्तव्यं भवति, किन्तु अत्र विशेषेण प्राप्तस्वरः प्रवर्तत एव। अतः सर्वस्वरापवादत्वं नास्ति। यः स्वरः पूर्वं सञ्जातः सदस्य स्वरः तं विहायैव प्राप्तस्वराणां स्थाने तत्र अनुदात्तस्वरं विदधाति इत्येव वक्तुम् उचितम्। अस्तु तावत्। अत्र अग्रे विचारः प्रवर्तते यत्
किं पुनः अनुदात्तस्य अन्तः उदात्तः भवतु आवेशित आदि। अत्र यत्रोदात्तलोपः तस्य आदिः अनुदात्तस्य आदिः उदात्तः भवति अथवा अन्तः उदात्तः भवति। किं पुनः अनुदात्तस्य अन्तः उदात्तः भवति आवेशित आदिः उदात्तः भवति। अत्र अयं प्रश्नः कथं समागतः एतद् विषये विचारयामः। यतोहि किमस्ति अन्तः इत्यस्य अत्र अनुवृत्ते अन्तग्रहणम् अनुवर्तते। अतः अन्तग्रहणस्य अनुवृत्तेः सत्वात् अन्तस्य उदात्तता भवति इत्युच्यते। यदा अन्तः इत्यस्य अनुवृत्तिः न क्रियते अस्यावस्थायां तदा क्रमस्य अनुलंघनात्, यतोहि पूर्वं क्रमेषु तत्र पूर्वम् आदि भवति, अनन्तरं मध्या भवति, अनन्तरम् अन्तः भवति। अतः क्रमे आदेः एव सत्वात् आदेः उदात्तता भवति इति पक्षद्वयस्य स्थितिः वर्तते। अतएव अत्र निर्णयाय अयं प्रश्नः उत्थापितः भाष्यकारेण। अत्र समाधानत्वेन अत्र वदति, समाधानत्वेन दोषोपस्थापनाय अन्तः इति चेत् श्नम् स युष्मदस्मदिदं किं लोपेषु स्वरः। अन्तः उदात्तः इदं क्रियते चेत् तर्हि बहुत्र दोषः भवति। कुत्र दोषः भवति? श्नम् इति विकरणं, स इति विकरणं, युष्मद शब्दः, स्मद शब्दः, इदं शब्दः, किं शब्दः, एतेषु लोपेषु स्वरः न सिद्ध्यति। यथा श्नम् इत्यत्र अत्र बिन्दसे बिन्दाते बिन्दते, एवं खिंसे खिंदाते खिंदते तृष्णं प्रत्ययः भवति। अत्र आते इत्यत्र अन्तः उदात्तः स्यात्। एवं स इत्यस्य दुःखातां माहि दुःखातां माहि दुःखातां रक्षा प्रत्ययः वर्तते। युष्मद् अस्मद् इत्यत्र युष्मभ्यम् अस्मभ्यम् इत्यत्र अस्मद् शब्दः वर्तते, युष्मद् शब्दः वर्तते। इदं किम् इत्यत्र इदम् इत्यत्र इयान्, किम् इत्यत्र क्रियान् इति वर्तते। येसुन् प्रत्ययः अत्र भवति। इदम् इत्यत्र किम् इत्यत्र तेन इयान् कियान् इति भवति। तर्हि अन्ते उदात्ते अत्र किं स्यात्, कश्च दोषः स्यात् इति विषये अत्र कैयटः विचारयति। अत्र कैयटदृष्ट्या वयं विचारयामः। कैयटः किं कथयति? विन्दाते खिन्दाते इत्यत्र अत्र विधविचारणे खितदैन्ये इत्यनयोः रूपे एते वर्तेते विन्दाते खिन्दाते इति। तास्यनुदात् लसर्धातुकम् अनुत्तम लसर्धातुकस्य अनुदात्तत्वम् इति रीत्या अत्र श्नमः प्रत्ययत्वात् उदात्तं भवति। आताम् आथाम् इति अनुदात्तौ भवतः। श्नसोरल्लोपः इस सूत्रेण अकारस्य लोपः भवति। तत्र अकारस्य उदात्तम् इष्यते, एकारस्य प्राप्नोति। अत्र आताम् इत्यत्र अर्थात् आते इत्यत्र किं स्यात्? एकारस्य तत्र उदात्तत्वम् आकारस्य इष्यते आदित्वात्, किन्तु अन्तग्रहणात् तत्र एकारे प्राप्नोति।
चेदुच्यते ननु आगमाः अनुदात्ताः भवन्ति इति अश्रमः अनुदात्तत्वं प्राप्नोति। एवं उच्यमाने कथ्यते तन्मध्ये पतितः तद्ग्रहणेन गृहीति इत्यनेन धातुस्वरः परत्वात् आगमानुदात्तत्वं बाधते। धातुस्वरः आगमानुदात्तत्वं बाधते। एवं अत्र अयं दोषः उत्थापितः। माधुक्षताम् इति किमस्ति? अत्र यथा पूर्वमुक्तम् आसीत् दुः धातोः लुङ्लकारस्य मध्यम पुरुषस्य प्रथम पुरुषस्य मध्यम पुरुषस्य द्विवचनस्य अत्र रूपद्वयं दुःखातां दुःखाथाम् इति। अत्र अनुदात्तात् इति सार्वधातुकम् अनुत्तम इति सूत्रेण अत्र आताम् आथाम् इति अनुदात्तं भवति। सः प्रत्ययस्वरेण अन्तोदात्तः वर्तते। सस्याच इति अकार लोपः मांग प्रयोग अडागम निवृत्त्यर्थः अटि इति सति पदम आद्युदात्तं भवति। हि शब्द प्रयोगः अत्र वर्तते। हि च इत्यनेन निघात प्रतिषेधार्थः वर्तते। निघातः न भवति इत्यर्थः। एवं युष्मभ्यम अस्मभ्यम इत्यत्र युष्मद् अस्मत् शब्दात् अत्र भ्यस् प्रत्ययः। युष्म शब्द असम शब्द और अंतोदात्त है। भ्यस यह वर्तते सह अनुदात्तो सुपितुत्रेण अनुदात्ता तस्थाने यह अभ्यम आदेशः वर्तते सोपि अत्र अनुदात्तः भवति। शेषे लोपः टिलोपः इति प्रक्रिया श्रयेण चेदुद्भावनम् तो यदा तु भ्यम इति आदेशः शेषे लोपश्च अन्त्यलोपः तदा दोषाभावः। एवं अत्र प्रश्नः भवति। इयान् इत्यत्र किमिदं वो घ इति सूत्रेण घ प्रत्ययः अत्र वतु प्रत्ययः भवति। स च पित्वात् अनुदात्तः वर्तते वतु प्रत्ययः। वकारस्य च अत्र घ भवति। घस्य इय इति आदेशः भवति। इदं किमो रीस् की इति ईश की शब्दौ आदेशौ अत्र स्यात्। अर्थात् इदम् इत्यस्य स्थाने ईश इति शब्द इति आदेशः किम शब्द स्थाने की इति आदेशः। यसेत् अत्र इकारस्य लोपः भवति तेन इयान् कियान् इति रूपं सिद्ध्यति। एवं रूपेण अत्र आगतः विचारः। अग्रेपि एतस्मिन् भूयान् विचारः वर्तते किन्तु समयाभावात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।